शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम् सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। वयमिदानीं षष्ठाध्यायं पठामः। षष्ठाध्याये द्वात्रिंशत्तम श्लोकः अस्माभिः पठितः, अत्यन्तं सुन्दरः श्लोकः। आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन स्वस्य दृष्टान्तेन। आत्मौपम्येन इत्युक्ते आत्मना सह उपमानं कृत्वा, अर्थात् स्वदृष्टान्तेन। यथा मम सुखम् इष्टम्, मम यथा सुखम् इष्टं भवति दुःखम् अनिष्टं भवति, एवमेव सर्वेषां प्राणिनामपि, सर्वेषाम् अन्यप्राणिनामपि सुखमेव इष्टं भवति दुःखम् अनिष्टं भवति इति आत्म उपम्यम्, आत्मना सह उपमानं कृत्वा सर्वत्र समं पश्यति। समं पश्यति सर्वत्र परमात्मानं पश्यति, सर्वेषु जन्तुषु सर्वेषु प्राणिषु परमात्मानमेव पश्यति। सः सुखं वा यदि वा दुःखम्, आत्मनः सुखं परेषां सर्वेषां सुखमिति न। मह्यं काफी रोचते, सर्वेषां सर्वेभ्यः काफी रोचते इति न चिन्तनीयम्। मम सुखं सर्वेषां सुखं, मम दुःखं सर्वेषां दुःखमिति न। यथा सुखं मम इष्टं भवति, कस्मिंश्चित् वस्तूनि मम सुखं वर्तते, एकस्मिन् विषये मम सुखं वर्तते, अन्यस्मिन् विषये सुखं वर्तते। अतः सुखम् इति तत्र मुख्यविषयः, सुखं मम इष्टं भवति। तथैव सर्वेषां सुखहेतु कारणानि अन्यानि भवन्ति, सुखकारणानि मम सुखकारणानि कानिचित् भवन्ति, तेषां सुखकारणानि अन्यानि भवन्ति। परन्तु यथा सुखं मम इष्टं भवति तथा अन्येषामपि सुखम् इष्टमेव भवति, दुःखम् अनिष्टं भवति इति चिन्तनम्। आत्मौपम्येन, आत्मना सह उपमानं कृत्वा इति उत्तमश्लोकः अस्माभिः दृष्टः। अनन्तरं अर्जुनस्य शङ्का भवति, अर्जुनस्य मनसि शङ्का उदेति, कथं भवान् त्वं तु समदृष्टिः, समदृष्टिम् अधिकृत्य भवान् वदति, परन्तु एषा समदृष्टिः अत्यन्तं दुष्करम् इति मन्ये। मनसः चञ्चलत्वात् मनः अत्यन्तं चञ्चलं भवति खलु, अतः एतादृशी स्थितिः अतीव दुष्करा भवति इति मम मतिः इति अर्जुनस्य मनसि कश्चित् संशयः उत्पन्नः। इदानीम् अनन्तरश्लोकं पश्यामः। अनन्तरश्लोकं पठतु श्रीनिवास। तथैव अर्जुन उवाच, योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन, एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। अत्र अर्जुनस्य शङ्का एवमस्ति, यः अयं योगः त्वया प्रोक्तः। अयं योगः इत्युक्ते ध्यानयोगः, ध्यानयोगमधिकृत्य एव श्रीकृष्णः वदति खलु, अतः ध्यानयोगः अयं योगः। इदानीं विद्युत् आगता, गतः किञ्चिदिव वातानुकूलम् इदानीं चालयामि। ओके, यथा ध्यानयोगः त्वया प्रोक्तः साम्येन, साम्येन मधुसूदन, एतस्य अहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। एतस्य इत्युक्ते अस्य योगस्य, अस्य योगस्य चिरां स्थितिम् अहं न पश्यामि इति अन्वयः। त्वया कश्चित् योगः प्रोक्तः, एतस्य योगस्य स्थिरां स्थितिं, स्थितिः इति स्त्रीलिङ्गशब्दः खलु, अतः स्थिरां स्थितिम् अहं न पश्यामि। स्थिरा न भवति, अस्थिरा एव भवति अयं योगः, तस्य स्थितिः अस्थिरा भवति इति। एवं कस्मात् कारणात् इत्युक्ते मनः अत्यन्तं चञ्चलं, स्थितिः कदाचित् किञ्चित् कालपर्यन्तं भवति, अनन्तरं मनः अन्यत्र आकृष्टं भवति इति अर्जुनस्य मनसि शङ्का। पश्यामः, यः अयं योगः, योगः इत्युक्ते अत्र ध्यानयोगः त्वया प्रोक्तः साम्येन, साम्यं सर्वत्र समदृष्टिः इति भगवता उक्तं खलु, समदृष्टिः विषमदृष्टिः इति अत्र विषयद्वयं। समदृष्टिः, समदृष्टिः इत्युक्ते आत्मौपम्येन सर्वत्र दर्शनं, सर्वेषु प्राणिषु आत्मौपम्येन एव अस्माकं व्यवहारः भवति, अस्माकं व्यवहारः सर्वदापि आत्मौपम्येन भवति।
यत् यथा मम एतत् सुखं न ददाति, यथा मम सुखम् इष्टं भवति एवमेव तस्यापि सुखं भवतु इति एव इत्येवं चिन्तनं समदृष्टिः. अन्यसामान्यार्थः किं भवति समदृष्टिः इत्युक्ते? सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ इति अन्यत्र सामान्यार्थः. अत्र तस्मिन् सन्दर्भे अर्थः कः इत्युक्ते, सुखं वा भवतु दुःखं वा भवतु तत्र समदृष्टिः भूत्वा तत्र तत्र सुखदुःखौ अपरिगणय्य भवान् व्यवहरतु इति अत्र विषयः. परन्तु तत्र तस्मिन् सन्दर्भे परन्तु अत्र साम्यदृष्टिः इत्युक्ते किम्? आत्म उपम्येन, आत्मना सह उपमानं कृत्वा, यत् यथा मम कस्मिंश्चित् विषये सुखमस्ति तस्यापि तस्य सुखहेतु कारणानि अन्यानि भवन्ति, सुखकारणानि अन्यानि भवन्ति. मम कृते उदाहरणतया मम कृते यथा यदा अहं भागवतं वा भारतं वा पठामि महान्तं सुखम् अनुभवामि. अन्यः कश्चित् अन्यत् पुस्तकं पठित्वा सुखम् अनुभवति, किमपि अन्यत् कार्यं कृत्वा सुखम् अनुभवति, तस्य सुखकारणानि अन्यानि भवन्ति. अतः तस्य सुखे मम हस्तक्षेपः मास्तु इति भगवान् अपि वदति. जोषयेत् सर्वकर्माणि इति भगवान् अपि वदति खलु, न बुद्धिभेदं जनयेत् अज्ञानां कर्मसंज्ञानाम् इति वदति. अतः सर्वेषु विषयेषु अपि सः कस्मिंश्चित् वस्तूनि सुखं प्राप्नोतु, तस्य सुखं तत्रैव अस्ति भवतु इति. यदि पुत्राणाम् अस्माकं पुत्राणां शिक्षणं करणीयं तत्र वक्तव्यं भवति, एवं मा करोतु, एवं न करणीयम् इति शनैश्शनैः तत्र उपदेशः दातव्यः. परन्तु अन्ये जनाः ये भवन्ति ते सर्वे जनाः न उपदेष्टव्याः भवन्ति खलु. अतः सर्वेषां विषये अत्र मुख्यः विषयः कः इत्युक्ते, शङ्कराचार्याः वदन्ति अहिंसकः न कस्यचित् अपकारं करोति इति. यः कश्चित् सुखम् अनुभवति कस्मिंश्चित् सन्दर्भे तस्य हानिः अथवा अपकारः न करणीयः इति, अपकारः न करणीयः इति. शङ्कराचार्याणां भाष्यं तत्र पश्यामः चेत् अहिंसकः तस्य न कस्यापि अपकारं करोति. शङ्कराचार्याणां भाष्यम् एकवारं पश्यामि. शङ्कराचार्यः किं स्थिरां चलत्वा स्थितिं स्थिराम् अत्र शङ्कराचार्याणां भाष्ये सम्यक् स परमयोगी उत्कृष्ट सर्वयोगिनां मध्ये सर्वप्राणिनां दुःखं सर्वभूतेषु समं पश्यति न कस्यचित् प्रतिकूलम् आचरति इति लिखन्ति शङ्कराचार्याः. न कस्यचित् प्रतिकूलम् आचरति अर्थात् न कस्यापि अपकारं करोति. एवमेव अहिंसकः इति अर्थः इति, अहिंसकः तस्य य एवम् अहिंसकः सम्यक् दर्शननिष्ठः स योगी परमो मतः इति तस्मात् पूर्वस्मिन् श्लोके एकत्रिंशत्तमश्लोके दृष्टं. द्वात्रिंशत्तमश्लोकस्य भाष्ये शङ्कराचार्याणां भाष्ये इदानीम् अस्माभिः त्रयस्त्रिंशत्तमश्लोकः पठ्यते खलु. अत्र शङ्कराचार्याणां भाष्यं बहु नास्ति, एकमेव वाक्यं वर्तते अत्र. परन्तु अत्र विषयः कः इत्युक्ते, सः सर्वत्रापि अहिंसकः, परेषां हानिं कुत्रापि न करोति न कारयति, एवमस्ति. अस्य योगस्य अहं न पश्यामि इत्युक्ते अयं योगः भवति इति सम्भावना नास्ति इति, न सम्भावयामि इति. मम मनसि अयं योगः प्राप्तुं शक्यते इति सम्भावना नास्ति इति, सम्भावना इत्युक्ते पासिबिलिटि, अयं योगः सिद्ध्यति इति सम्भावना नास्ति. ऐ डोण्ट् होप् इति, ऐ हेव् नो होप् इति वदामः खलु, एवं तस्य सम्भावना नास्ति. एतस्य अहं न पश्यामि. चञ्चलत्वात् स्थितिं स्थिरां, चञ्चलत्वात् कस्य चञ्चलत्वात्? मनसः चञ्चलत्वात्, मनः एव चञ्चलं खलु. अग्रिमश्लोकेपि वदति चञ्चलत्वात् स्थितिं स्थिराम्. यावत्पर्यन्तम् अत्र विषयः कः इत्युक्ते, यावत्पर्यन्तं मनसः स्थिरत्वं निश्चलत्वं निर्मलत्वम् इति वस्तुद्वयं वर्तते इति मया बहुवारम् उक्तं खलु. निर्मलत्वं कथा लभ्यते? निर्मलत्वं कर्मयोगस्य अनुष्ठानेन एव लभ्यते. कर्मयोगस्य सम्यक् अनुष्ठानेन चित्तशुद्धिः लभ्यते, तदेव निर्मलत्वम् इति. अनन्तरं च निश्चलत्वाय किं करणीयं? यथा अस्माभिः पञ्चमाध्याये दृष्टः तत्र एवं योगाभ्यासः करणीयः. इदानीम् आत्मसंयमादनन्तरं
ध्यानयोगे प्रवेष्टव्यः। ध्यानयोग इत्युक्ते आत्मविचारः। ज्ञान इत्युक्ते क अत्र अस्मिन् सन्दर्भे कः अर्थः? आत्मविषये विचारः एव। एकस्मिन् विषये तैलधारावत् तुल्यप्रत्ययसन्ततिः इति वदामः खलु। उदाहरणतया आत्म यः कश्चित् ओङ्कारस्य उपासनां करोति, ओङ्कारस्य उपासनासमये अन्ये विषयाः मनसि न आनेतव्याः, अन्यान् विषयान् बहिः अपसार्य एक अत्र ओङ्कारविषये एव, ओङ्कारः कथं प्रतीकः भवति, ओङ्कारः कथं प्रतीकः भवति, ओङ्कारः कथं ब्रह्मणः वाचकः भवति, ब्रह्मणः प्रतीकत्वेन वाचकत्वेन इति भाष्ये वयं पठामः खलु। अतः वाचकः कथं भवति ओङ्कारः, एवमेव प्रतीकः कथं भवति इत्येवं तस्मिन् विषये एव यदि मनः तुल्यप्रत्ययाः सर्वे मनसि तुल्यप्रत्ययाः भवन्ति चेत् तादृशी प्रत्ययसन्ततिः, सन्तति इत्युक्ते प्रवाहः, तादृशः प्रवाहः अथवा तादृशी सन्ततिः तदेव उपासनम् इति कथ्यते खलु। अतः एवं मनसः स्थिति कथं सामान्यरूपेण कथं भवति? चञ्चलं भवति। अत एव अहं स्थिरां स्थितिं निश्चलत्वं भवति इति सम्भावना मम मनसि नास्ति इति अर्जुनः अस्मादृशानां सर्वेषां प्रतिनिधिः इव दृश्यते। अस्माकम् अनुभवः यथा भवति तम् अनुभवम् एव मनसि निधाय अर्जुनः श्रीकृष्णस्य पुरतः स्वस्य दुःखं निवेदयति, मम स्थितिः ईदृशी अस्ति, भवान् तु किमपि वदति साम्य समदृष्टिः भवतु इति, परन्तु मम मनः इतस्ततः आकृष्टं भवति इति अस्माकं यः अनुभवः भवति स एव अनुभवः अत्र अर्जुनेन निवेद्यते श्रीकृष्णस्य पुरतः। एवमस्ति, इदानीम् अस्माकं दृष्टिः इत्युक्ते समदृष्टिः, विषमदृष्टिः। विषमदृष्टेः कारणानि कानि? विषमदृष्टेः कारणानि इत्युक्ते रागद्वेषादीनि एव। तत्र मधुसूदनमहाशयः लिखति अस्मिन् सन्दर्भे विषमदृष्टेः कारणानि कानि इत्युक्ते अस्य श्लोकस्यैव व्याख्यायां, साम्येन समत्वेन चित्तगतानां रागद्वेषादीनां विषमदृष्टिहेतूनां निराकरणेन। विषमदृष्टिहेतु हेतवः के इत्युक्ते रागद्वेषादयः, रागद्वेषादयः एव विषमदृष्टिहेतवः। समदृष्टि विषमदृष्टि कस्मिंश्चित् विषये मम रागः वर्तते, अत एव तत्र तद्विषये प्रीतिः भवति। कस्मिंश्चित् मनुष्ये मम द्वेषः भवति, द्वेषः भवति चेत् तत्रापि मम दृष्टिः समं न भवति, विषममेव भवति। अतः विषमदृष्टेः कारणानि कानि इत्युक्ते रागद्वेषादीनि एव विषमदृष्टेः कारणानि इति मधुसूदनसरस्वती व्याख्यायां वयं द्रष्टुं शक्नुमः। हे मधुसूदन, एतस्य विद्यमानतां दीर्घवर्तिनीं न पश्यामि न सम्भावयामि, अस्य सम्भावना अस्ति, अयं योगः सिद्ध्यति इति मम सम्भावना अपि मम मनसि नास्ति इति अर्जुनः वदति। अनन्तरश्लोके अपि श्री अर्जुनः तमेव वर्णयति, रागद्वेषादिषु बद्धं मनः, मनः अस्माकं मनः रागद्वेषादिषु बद्धमेव, अथवा रागद्वेषादिभिः इत्यपि, रागद्वेषादिभिः अस्माकं मनः बद्धम् अस्ति। तत् बद्धं मनः कथं बहिः आनेतव्यं, बहिः आकृष्टव्यं, कर्षणीयं, कथं बहिः कर्षणीयं, कर्षणं मीन्स् पुलिङ्ग्, हौ टु पुल् इट् औट् इति वदामः खलु, एवं कथं कर्षणीयम् इत्युक्ते कश्चित् कर्षकः वर्तते, कः कर्षकः इत्युक्ते श्रीकृष्णः, अत एव हे कृष्ण इति वदति। तत्र वयं पश्यामः व्याख्याकाराः किं कुर्वन्ति, तत्र शब्दानाम् औचित्यम् अथवा श्रीकृष्णः इति सम्बोधनं वर्तते, हे कृष्ण इति, तस्य सार्थक्यं तत्र वर्णयन्ति, अस्य सम्बोधनस्य सार्थक्यं किम् अत्र अस्मिन् सन्दर्भे अत्यन्तं सार्थकमस्ति इति अत्र वयं पश्यामः। अनन्तरं श्लोकं पठतु श्रीनिवास, चञ्चलं हि मनः कृष्ण। चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्रूढम् तस्याहं निग्रहं मन्ये तयोरिव सुदुष्करम्। वायोरिव सुदुष्करम्। ओके ओके, उत्तमम्। अत्र पश्य पद श्लोकः कीदृशः, श्लोकस्य पदविभागः कथमस्ति इत्युक्ते, चञ्चलं हि मनः कृष्ण प्रमाथि बलवत्
दृढ़ तस्य अहम् निग्रहम् मन्ये वायोः इव सुदुष्करम् वायोः इव सुदुष्करम् मनः अत्यन्तम् चञ्चलम् हे कृष्ण इति सम्बोधनम् मनः अत्यन्तम् चम्पलम् प्रमाथि बलवत् दृढम् इत्येतानि सर्वाण्यपि विशेषणानि चञ्चलम् इति एकं विशेषणं प्रमाथि बलवत् दृढं चत्वारि विशेषणानि तत्र सन्ति चञ्चलं चलं चञ्चलम् इति शब्दः पूर्वमपि दृष्टः शब्दः चञ्चलं चलं चञ्चलं सर्वदा चलति एव सर्वदा तत् चञ्चलत्वादेव चञ्चलत्वादेव अस्माकं सर्वेषां सर्वे अनर्थाः चञ्चलत्वादेव भवन्ति खलु मनसः चञ्चलत्वादेव चञ्चलं हि हि इत्युक्ते प्रसिद्ध्यर्थे प्रसिद्धि प्रसिद्धि द्योतनार्थं यस्मात् इति न अथवा यस्मात् इत्यपि वक्तुं शक्नुमः पूर्वस्मिन् श्लोके किमुक्तम् एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिरां हि यस्मात् हे हे कृष्ण मनः चञ्चलमस्ति अत्यन्तं चञ्चलमस्ति प्रमाथि अपि वर्तते पाप अत्र कृष्णशब्दस्य अत्र शङ्कराचार्याः अपि लिखन्ति किं लिखन्ति शङ्कराचार्याः इत्युक्ते शङ्कराचार्याणां भाष्ये कृष्यते कृष्यतेः विलेखनार्थस्य रूपम् इति कृष्यति कर्षति कर्षति अथवा कृष्यते विलेखनम् इत्युक्ते भक्तजनपापादिदोष आकर्षणात् कृष्णः इति भक्तजनानां पापादीनां पापादिदोषानां कर्षणात् दोष आकर्षणात् कृष्णः दोषाणाम् आकर्षति इति आकर्षति इति कृष्णः अथवा कर्षति कर्षधातोः अन्यः व्याख्याकारः कर्षति इत्युक्ते नाशयति इति कृषति निवारयति इत्यपि मधुसूदनसरस्वती लिखन्ति पापादिदोषान् कृषति अर्थात् निवारयति अत्र कृषकः इत्युक्ते श्रीकृष्णः एव अत्र कृषकः अस्मादि पापादिदोषान् कृषति निवारयति अथवा अन्यः अर्थः अपि अर्थः अन्यम् अर्थं ददाति पापादिदोषान् कृषति निवारयति एवमेव पुरुषार्थान् अपि आकर्षति दोषान् कर्षति निवारयति नाशनं करोति नाशयति एवमेव किं तत्र पुरुषार्थास्सन्ति खलु चत्वारः पुरुषार्थाः पुरुषार्थान् प्रापयति पुरुषार्थान् अस्माकं समीपम् आकर्षयति आकर्षति प्रापयति इति मम मनः अपि इत्युक्ते अस्माकं मनः अपि विषयेभ्यः आक्रष्टुं शक्नोति विषयेषु आसक्तं मनः विषयेषु लग्नं मनः विषयेषु बद्धं मनः तत् मनः कथम् आकर्ष्टव्यम् इत्युक्ते कृष्णः एव अस्माकं सहायः भूत्वा मनः ततः आक्रष्टुं शक्नोति इति अर्थः कृष्णा विल् बि एबल् टु हेल्प् अस् औट् इन् पुलिङ्ग् दट् मैण्ड् फ्रम् दि आब्जेक्ट्स् इति एवं विषयेभ्यः आक्रष्टुं स एव शक्नोति इति अत्र अस्मिन् सन्दर्भे अर्थं वक्तुं शक्नुमः इति अत्र सर्वत्र बहुषु प्रदेशेषु गीतायां वयं पश्यामः एतानि सम्बोधनानि अत्यन्तं सन्दर्भ उचितानि भवन्ति सन्दर्भोचितानि कुत्रचित् हे ऋषीकेश इति वदति ऋषीकम् इत्युक्ते इन्द्रियं ऋषीकाणाम् ईशः ऋषीकेशः मधुसूदनः मधु नामकं राक्षस इत्युक्ते मधु मीन्स् डल्नेस् अर्थात् किलर् आफ् डल्नेस् डिस्ट्रायर् आफ् डल्नेस् इति कुत्रचित् सन्दर्भं मनसि निधाय वयं पठामः चेत् ओ अत्यन्तं सन्दर्भानुकूलमस्ति अयम् इदं सम्बोधनम् इति वयं ज्ञातुं शक्नुमः चञ्चलं हि मनकृष्ण प्रमाथि प्रमथनशीलं मथनाति मनः मथनाति इति मन्मथः इति वयं जानीमः खलु मनः मथनाति अयमपि मनः किं करोति मथनाति विक्षोभयति प्रमाथि अस्मान् मनः एव कं विक्षोभयति इत्युक्ते मनुष्यं विक्षोभयति मनः मनुष्यं विक्षोभयति इन्द्रियाणि विक्षोभयति एवं प्रमाथि प्रमथनाति प्रमथनशीलमस्ति अस्य इति विषयः अथवा विषय कामनाः भवन्ति खलु कामनाभिः अस्मान् विक्षोभयति कामना अनेकाभिः कामनाभिः अस्मान् विक्षोभयति इति प्रमाथि एवमेव बलवत्
బలవతి ఇత్యుక్తే అత్యంతం బలవాన్ ఇతి పుంలింగ శబ్ద బలవత్ ఇతి నపుంసకలింగ శబ్ద బలవత్ కథం బలవత్ కస్మాత్ కారణాత్ బలవత్ పండితమపి పరవశం కరోతి ఇతి మధుసూదన సరస్వతి లిఖతి. పండితమపి యద్యపి సహ జ్ఞానీ భవతి తమ్ అపి పరవశం కరోతి. పరవశ ఇత్యుక్తే స్వవశేన భవతి. అయం పరవశ అభవత్ ఇత్యుక్తే కః అర్థః? స్వవశేన నాస్తి, స్వవశే నాస్తి, అత్ర ఇంద్రియాణం వశే వర్తతే. మనః అన్యత్ర గచ్చతి, యథా అస్మాకం మిత్రం విశ్వామిత్రః వర్తతే, ఏవం మనః అన్యత్ర గచ్చతి, ఏవం తత్ర పరవశో భవతి. ఏవం మన పండితమపి పరవశం కరోతి, తత్ర తస్య నియంత్రణం అత్యంతం దుష్కరం భవతి బలవత్ దృఢం. అత్ర శంకరాచార్యాణాం భాష్యే తంతునాగవత్ ఇతి తత్ర ఉపమా ఉపమాం వర్ణయంతి. దృఢం తంతునాగవత్ అచ్చేద్యం అచ్చేద్యం ఇది లిఖంతి. తంతునాగవత్ తంతునాగ ఇది కశ్చిత్ సర్ప విశేష, సముద్ర సర్ప విశేష. అత్యంతం దృఢం భవతి తస్య శరీరమితి తత్ర కథాసు దృశ్యతే. తత్ర పాఠాంతరమపి వర్తతే. తంతునాగవత్ ఇది అత్ర వర్తతే ఖలు, తంతునాభ ఇది పాఠాంతరమపి వర్తతే. తంతునాగ ఇత్యుక్తే కశ్చిత్ సముద్ర సర్ప విశేష, పరంతు తంతునాభ ఇది పాఠాంతరం వర్తతే. తంతునాభి శబ్దస్య అర్థః కః? ఊర్ణనాభి ఇతి. ఊర్ణనాభి ఇతి తంతూన్ సృజతి ఖలు, యథోర్ణనాభి సృజతే గృహతే వా ఇతి మంత్రః వర్తతే. ఏవం తంతూన్ నిర్మాతి అథవా తంతూన్ సృజతి, స్వశరీర స్వశరీరాత్ తంతూన్ సృజతి, పునః అంతః స్వీకరిష్యతి. తంతు తంతూనాం జాలం నిర్మాతి, జాలం నిర్మాయ తత్ర కీటాన్ ఆకర్షతి. జాలం నిర్మాయ లఘు లఘు కీటాన్ తత్ర తత్ ఆకర్షతి ఆకర్షతి అథవా బధ్నాతి, కీటాన్ బధ్నాతి ఖలు. ఏవం మనసః అపి వాసనానాం జాలం నిర్మాయ, వాసనానాం జాలం జాలం నిర్మాయ మనుష్యం బధ్నాతి ఇది, మనుష్యం బధ్నాతి. అత ఏవ తంతునాభః ఇది పాఠాంతర పాఠాంతరం వర్తతే. తస్య ప్రమాధి బలవత్ దృఢం, దృఢం శబ్దస్య వ్యాఖ్య ఏతత్ సర్వమపి. ఏషమస్తి దృఢం, కథం దృఢం ఇత్యుక్తే శంకరాచార్యాణాం భాష్య తంతునాగ ఇతి, అన్యత్ర తంతునాభ ఇత్యపి వర్తతే. అతః తస్య నియంత్రణం, నియంత్రణం శనైః శనైః కరణీయం. బలేన నియంత్రణం కర్తుం ఇచ్ఛామః చేత్ న భవతి. బలేన విషయాకృష్టం మనః కిం భవతి? పునః పునః తత్ర గచ్చతి. అత ఏవ శనైః శనైః నిగ్రహీతవ్యం భవతి ఇతి అత్ర విషయః. తస్యాహం నిగ్రహం మన్యే. తస్య తస్య ఇత్యుక్తే ఏతస్య మనసః, ఏతస్య మనసః నిగ్రహం అహం కిం అహం మన్యే. నిగ్రహం వాయోః నిగ్రహమివ సుదుష్కరమితి. వాయోః నిగ్రహమివ, వాయుః కిం కరోతి? వాయుః ఏకత్ర న తిష్టతి, వాయుః సర్వత్ర ప్రసరతి ఏవ. ఉదాహరణతయా వయం కశ్చిత్ పుష్ప వృక్షస్య వా పుష్పగుల్మస్య వా సమీపం స్థిత్వా వాయుం తత్ర వాయుబంధనం కర్తుం ఇచ్ఛామః చేత్ కిం భవతి? వాయుః తత్ర బంధితుం న శక్నుమః, వాయుం బంధితుం న శక్నుమః. వాయుః అన్యత్ర చలతి, వాయుః సర్వత్ర చలతి. నన వయం తత్ర బెలూన్ మధ్యే స్థాపయిష్యామః ఇతి ఆధునికకాలే వక్తుం శక్నుమః, పరంతు శ్రీకృష్ణస్య కాలే తత్ర ప్లాస్టిక్ న ఆసీత్ ఖలు. శ్రీకృష్ణస్య కాలే వా కదాపి యదా వయం వృక్షస్య అథవా గుల్మస్య సమీపే స్థిత్వా వాయుం బంధితుం తత్ర ఏకస్మిన్ స్యూతే వా అన్యత్ర వా తత్ర బంధనం కర్తుం ఇచ్చామః చేత్ వాయుః సర్వత్ర ప్రసరతి ఏవ. న కేవలం తత్ర న తత్ వాయోః వానం యథా భవతి, వానం ఇత్యుక్తే బ్రీజ్, యథా భవతి అయం వాయుః అన్యత్ర గచ్చతి. అయం వాయు అన్యత్ర గచ్చతి అథ ప్రాయ దుర్గంధ అపి తస్య సమీపం ఆగచ్చతి. న కేవలం తత్ వాయోః అన్యః గుణః అపి వర్తతే, తమః గుణః వాయుః సర్వత్ర సర్వాసు దిక్షు ప్రసరతి ఇది ఏకః అర్థః. అన్యః అర్థః కః? వాయుః ఇత్యుక్తే శీఘ్రం, శీఘ్రగమనమేవ. వాయువేగః మనోవేగః ఇది వయం కథాసు పఠామః. వాయువేగేన గతవాన్, మనోవేగేన గతవాన్ ఇది అస్మాకం పురాణేషు వయం పశ్యామః. వాయోః వేగం కియత్, వేగ కియత్ ఇది ప్రాయః తస్మిన్ సమయే న జ్ఞాతః. ఇదానీం తు వాయోః గమనం, వాయోః వేగ కథం భవతి ఇది వయం ఇదానీం జ్ఞాయతాం, ఇదానీంతనకాలే జానీమః.
परन्तु वायोः वेगः इत्युक्ते मनोवेगः, मनोवेगवत् वायोः वेगम् इति पूर्वस्मिन् वेग वायुवेग इति पूर्वस्मिन् काले चिन्तयन्ति स्म जनाः. अत एव वायुर्वै क्षेपिष्ठा देवता इति, वायुः अत्यन्तं बलवान् क्षेपिष्ठा, सर्वान् सर्वाणि वस्तूनि क्षेप्तुं शक्नोति इति. वृक्षान् अपि उन्मूलयित्वा, यदा महान् वायुः झञ्झावातः इति वदामः खलु, यदा झञ्झावातः भवति तदा किं भवति, वृक्षान् अपि मूलैः सह निर्मूल्य इति वक्तुं शक्नुमः वा, निर्मूलनं कृत्वा, ओके, निर्मूलनं कृत्वा अथवा निर्मूलयित्वा अथवा निर्मूल्य किं करोति, क्षिपति. अत एव वायुर्वैक्षेपिष्ठा देवता इति, तस्य वायोः तत्र यजनसमये तत्र पठन्ति खलु अस्माकं ऋत्विजः. अतः वायुः सुदुष्करं, तादृशं वायु एवं वायुः एवं बलवान् भवति चेत् तं बलवन्तं कथं वयं निग्रहीतुं शक्नुमः, तादृशं बलवन्तं वायुं वयं न निग्रहीतुं शक्नुमः इति. यथा वायोः निग्रहम् अत्यन्तं सुदुष्करं भवति, एवमेव मनसः नियन्त्रणं, मनः अपि वेगेन गच्छति, मनः अपि वायुरिव सर्वत्र सर्वासु दिक्षु गच्छति एव, एकत्र न तिष्ठति. अस्मिन् समये मम मनः कुत्रचित् गन्तुं शक्नोति, एवम् अस्माकं स्थितिः भवति खलु. एवं तस्य एतस्य निग्रहम् अत्यन्तं दुष्करम् इति अहं चिन्तयामि इति अर्जुनस्य शङ्का वर्तते. इदानीं श्रीकृष्णः उत्तरं ददाति. इदानीं अनन्तरश्लोके, पञ्चत्रिंशत्तमश्लोके श्रीकृष्णस्य समाधानं पश्यामः. यद्यपि मनः अत्यन्तं चञ्चलं भवति, तथापि भवान् असन्तुष्टो मा भवतु, मा भूः, अथवा त्वम् असन्तुष्टो मा भू, किम् अभ्यासेन वैराग्येण च तत् मनं निगृहीतुं शक्नोषि एव इति, निगृहीतुं शक्नोषि एव इति श्रीकृष्णः वदति. अनन्तरश्लोकं पठतु श्रीनिवास, असंशयम्. तथैव श्रीभगवानुवाच, असंशयं महाबाहो मनो दुर्निग्रहं चलम्, अभ्यासेन तु कौन्तेय वैराग्येण च कृप्यते. पदविभागः एवमस्ति, असंशयं महाबाहो इति तत्र किं सम्बोधनं, मनः दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते. यदा शिष्यः किमपि पृच्छति, ओ मम मनसि सन्देहः वर्तते, संशयः वर्तते इति वदति चेत् आचार्यः किं करोति, किञ्चिदिव अङ्गीकरोति एव, असंशयम् अवश्यं त्वया यदुक्तं तत्र सत्यमस्ति इति किञ्चित् अङ्गीकृत्य एव समाधानं ददाति. त्वं मूर्खः इति न वदति. एवमेव अत्रापि अर्जुनः, श्रीकृष्णः अर्जुनं दृष्ट्वा किं वदति, असंशयं, यत् त्वया उक्तं तत् सत्यमेव. अर्जुनः अपि मूर्खः नास्ति इति अस्माभिः द्रष्टव्यम्. अर्जुनः अपि क्षत्रियः, वेदाध्ययनं कृतवान् अस्ति, शास्त्राणाम् अध्ययनं कृतवान् अस्ति, परन्तु प्रायः सम्यक् समन्वयं न कृतवान्, सम्यक् तस्मिन् विषये चिन्तनं न कृतवान्, प्रायः श्रवणं कृतवान् वा न वा न जानीमः, परन्तु शास्त्रान् अधीतवान्, परन्तु तस्मिन् विषये मननं निधिध्यासनम् इत्यादीनि न कृतवान्, अनन्तरं च तस्य समन्वयं न कृतवान्. अत एव एते संशयाः भवन्ति तस्य मनसि, यथा अस्माकं मनसि भवन्ति. असंशयं महाबाहो, रे महाबाहो, असंशयं, असंशयम् इत्युक्ते अत्र अव्ययशब्दः, अत्र यस्य यत्र संशयः एव नास्ति, यत्र अस्मिन् सन्दर्भे संशयः एव नास्ति, तत् असंशयम् इति. असंशयं हे महाबाहो, मनः दुर्निग्रहं, मनः दुर्निग्रहमस्ति, चलम् अस्ति. दुर्निग्रहम् इत्युक्ते दुःखेन निग्रहीतुं योग्यं, दुःखेन इत्युक्ते अतिकष्टेन एव निग्रहीतुं योग्यमस्ति इति, अतिकष्टेन एव निग्रहीतुं शक्यम् इति, अत् इत्यस्मिन् विषये शङ्का एव नास्ति इति, संशयः एव नास्ति, असंशयं. दुर्निग्रहं चलं च, चलम् अत्यन्तं चलं वर्तते, अभ्यासेन, परन्तु अत्र अभ्यासेन वैराग्येन, अभ्यासवैराग्यान वैराग्ययोः प्रसक्तिः पूर्वमपि अस्माभिः कुतचित् पूर्वश्लोकेषु दृष्टः, अभ्यास
अभ्यासः एकः, वैराग्यः एकः इति. अभ्यासवैरपक्षपक्षिणः पक्षद्वयमपि, पक्षिणः पक्षद्वयमपि वर्तते, अभ्यासः वैराग्यः इति. तत्र श्लोकम् इदानीं स्मरामि झटिति. अत्र श्लोकः अपि वर्तते खलु, पक्षिणः यथा पक्षिणः पक्षद्वयं वर्तते, पक्षद्वयं यदा वर्तते तदा एव पक्षी तत्र उड्डयितुं शक्नोति, नो चेत् उड्डयितुं न शक्नोति. एवमेव साधकस्य वैराग्यः अपि वैराग्यमपि अपेक्ष्यते, अभ्यासः अपि अपेक्ष्यते. अभ्यासशब्दस्य अर्थः कः? अभ्यासशब्दस्य अर्थः एकस्मिन्नेव विषये यदा उपासनाशब्दस्य अर्थः वर्तते, स एव अर्थः अत्रापि अत्रापि दर्शितः. शङ्कराचार्याणां भाष्ये समानप्रत्यय आवृत्तिः इति ते वदन्ति. समानप्रत्यय आवृत्तिः, समानप्रत्यय, प्रत्यय इत्युक्ते थाट्, आङ्ग्लभाषायां थाट् इति वदामः खलु, सिमिलर् थाट् प्रोसेस्. समानप्रत्ययानाम् आवृत्तिः. अन्यत्र तुल्यप्रत्ययसन्ततिः इति बहुवारम् उक्तं मया, तुल्यप्रत्ययानां सन्ततिः प्रवाहः इति. एवम् अभ्यासशब्देन समानप्रत्ययानाम् आवृत्तिः, अर्थात् एकस्मिन्नेव विषये तुल्यप्रत्ययानां पुनः पुनः चिन्तनं, पुनः पुनः चिन्तनम्. उदाहरणतया कस्मिंश्चित् विषये किमपि कार्यं, सर्वकार्येषु अपि, उदाहरणतया किमपि व्रतं कुर्मः वयम् अस्माकं गृहे, किमपि व्रतम्, अनन्तव्रतं वा सत्यनारायणव्रतं वा किमपि व्रतं कुर्मः. अत्र भगवान् तत्र देवः, यः देवः तत्र निर्दिष्टः, तस्य स्वरूपं किम्? अनन्तः इत्युक्ते अनन्तस्य स्वरूपं किम् इत्यस्मिन् विषये तत्र काचित् कथा अपि भवति, किमपि तत्र तन्त्रमपि भवति. तस्मिन् तस्य देवस्य स्वरूपविषये यदि मनः चिन्तनं करोति चेत्, अथवा सत्यनारायण इति वदामः, सत्यम् इत्यस्य अर्थः कः, नारायणशब्दस्य अर्थः कः, अत्र व्रतसमये वा मया किं करणीयम् इति यदा चिन्तयति मनुष्यः, तद् चिन्तनं भवति, सम्यक् चिन्तनं भवति. एवम् अभ्यासः भवति. यदि एवम् अयम् एकः दृष्टान्तः. अन्यः उदाहरणतया अन्यत् उदाहरणं, प्रायः ओङ्कारोपासनं कुर्मः. ओङ्कार इदानीमेव मया उक्तः, ओङ्कारः प्रतीकत्वेन वा वाचकत्वेन वा इति, अथवा आत्मा अहं ब्रह्मास्मि इत्यस्मिन् विषये वयं चिन्तनं कुर्मः. तस्मिन् समये का युक्तयः, बह्व्यः युक्तयः तत्र उक्ताः खलु, काः का उक्तयः इति, युक्तयः इति युक्तीनां विषये चिन्तनं. तस्मिन् विषये अहं ब्रह्म कथं भवितुं शक्नोमि, अहं शब्दस्य अर्थः कः, ब्रह्म इत्युक्ते तस्य लक्षणं किम् इति अस्माभिः एकस्मिन्नेव विषये यदा मनः स्थापितं भवति चेत् तादृशी क्रिया अभ्यासः इति कथ्यते. अभ्यासः इति, अभ्यासेन तु कौन्तेय, हे कौन्तेय, वैराग्येण च. अभ्यासवैराग्याभ्यां तन्निरोधः इति पतञ्जलेः सूत्रमपि वर्तते. पतञ्जलेः योगशास्त्रात् अनेके व्याख्याकाराः पतञ्जलेः योगशास्त्रात् तत्र उट्टङ्कयन्ति. अनेकानि योगशास्त्रस्य योगसूत्राणि तत्र उट्टङ्कयन्ति अस्मिन् सन्दर्भे. मुख्यतः मधुसूदनसरस्वत्याः भाष्यम् अथवा व्याख्यां वयं पश्यामः चेत् तत्र मधुसूदनसरस्वत्याः व्याख्यायाम् एवमेव नीलकण्ठव्याख्यायामपि कुत्रचित् विस्तरेण तत्र पतञ्जलि सूत्राणां चर्चा तत्र विस्तरेण भवति. एवम् अत्रापि तत्र विस्तरेण तत्र दृश्यते. अत्र अभ्यासविषये अन्यः विषयः अपि वर्तते. अभ्यासः इत्युक्ते प्रातः पञ्चनिमेषपर्यन्तं वा पञ्चदशनिमेषपर्यन्तं वा अर्धघण्टापर्यन्तं वा अभ्यासः कृतः, पुनः त्यक्तः, विस्मृतः इति भवति चेत् अभ्यासः न तिष्ठति. अभ्यासः किञ्चित् कालमेव तिष्ठति. अतः अभ्यासः अपि दीर्घकाल, स तु दीर्घकाल नैरन्तर्यसत्कारासेवितो दृढभूमिः इति अन्यत् सूत्रं वर्तते पतञ्जलेः. अन्यत् सूत्रमपि वर्तते, दीर्घकाल न केवलं पञ्चनिमेषपर्यन्तं वा दशनिमेषपर्यन्तं वा, अपि तु दीर्घकालपर्यन्तं करणीयं. नैरन्तर्यम् अन्तरं विना करणीयं. यत्र यत्र वयं यद्यपि लोकव्यवहारे तिष्ठामः, लोकव्यवहारे वयं भवामः,
तथापि लोकव्यवहार समयेषु अपि तत्र अस्माकं स्वरूपं मनसि निधाय एव अस्माकं स्वरूपं मनसि निधाय एव लोकस्य लोकव्यवहारः अपि करणीयः इति विषयः. दीर्घकालनैरन्तर्यसत्कार सत्कार इत्युक्ते श्रद्धा श्रद्धया सत्कार सत्कार आसेवितः अनुष्ठितः इति. तदानीमेव दृढभूमिः भवति, अभ्यासस्य दृढा भूमिः भवति इति. अन्यथा दृढा भूमिः न भवति, सत्कारासेवितो दृढभूमिः भवति इति. एवम् अभ्यासः दृढभूमिः भवति इति. अत्र अभ्यासेन तु कौन्तेय वैराग्येण च. वैराग्यं कथं भवति? वैराग्यं शास्त्रश्रवणादेव. शास्त्रश्रवणात् शास्त्रेषु अनेकाः युक्तयः उक्ताः खलु. अनेक युक्तयः इत्युक्ते विषयेषु दोषदर्शनम् इति मुख्यः उपायः. विषयेषु दोषदर्शनं, अनेके दोषाः बहुवारम् अस्माभिः दृष्टानि. दोषाः के? विषयेषु दोषाः के इत्युक्ते विषयसुखं यद्भवति तत् अत्यन्तम् अल्पं भवति, अत्यन्तं तुच्छं भवति, अत्यन्तम् अल्पकालिकं भवति, न तु शाश्वतं भवति, एवमेव दुःखदायकं भवति, इत्येवं सातिशयं भवति, न तु निरतिशयं सुखम् इत्यादि दोषाः अनेके दृष्टाः खलु. एवं दोषदर्शनेन सर्वेषु सुखेषु अथवा भोगेषु दोषदर्शन अभ्यासवशात्, दोषदर्शनस्य अभ्यासवशात् शनैश्शनैः वैराग्यं मनसि सिद्ध्यति एव. शनैश्शनैः किञ्चिदिव वैराग्यं सिद्ध्यति एव. किञ्चिदिव अहं मम इति भावना अपि किञ्चिदिव शिथिलं भवति. एवं वैराग्येण च गृह्यते. अत्र च वैराग्येण च, अत्र च शब्देन किं सूच्यते? मधुसूदनः लिखति द्वयोः समुच्चयबोधनाय इति. द्वयोः इत्युक्ते अभ्यासस्य वैराग्यस्य च द्वयोः अपि समुच्चये, समुच्चय काम्बिनेशन्, समुच्चयबोधनाय इति. अभ्यासः करोति कश्चित् अभ्यासाय अभ्यासमेव करोति, कश्चित् वैराग्यमेव करोति इति न. एवं भवति चेत् न युक्तं भवति. अभ्यासः अपि तत्र अपेक्षितः, वैराग्यमपि तत्र अपेक्षितम् इति अत्र विषयः. द्वयोः समुच्चयः इति. तत्रापि निग्रहः अपि मधुसूदनः अन्यः अपि विषये अन्यत् अपि लिखन्ति. किं निग्रहः? तस्याहं निग्रहम् अभ्यासेन तु कौन्ते वैराग्येण च गृह्यते, निगृह्यते. निग्रहः द्विप्रकारः निग्रहः इति ते लिखन्ति. द्विप्रकारः कथम्? एकः निग्रहः हठात् बलेन, बलेन बलात्कारेण इति वदामः खलु, बलात् यद्यत् यद्यत् कृतं तत् किञ्चित् कालमेव तिष्ठति. अत एव शनैश्शनैः निग्रहः करणीयः इति. हठात् निग्रहणं कुर्मः चेत् तदपि झटिति गच्छति एव, तात्कालिकमेव भवति. तद् निग्रहः अपि तात्कालिकः एव भवति. एवम् अनन्तरम् अभ्यासः दीर्घकालनैरन्तर्यसत्कार आसेवितः एव दृढभूमिः भवति इति अत्र विषयः. वैराग्येण च गृह्यते. गृह्यते इत्युक्ते निगृह्यते, सम्यक् निगृह्यते, सम्यक् नियन्त्रितो भवति इति. सम्यक् नियन्त्रितं भवति मनः. नियन्त्रितं मनः खलु, नियन्त्रितं भवति. वैराग्येण च अभ्यासेन च मनः सम्यक् नियन्त्रितुं, मनः सत्यं सम्यक् नियन्त्रितुं वयं शक्नुमः इति अत्र अर्थः. अत्र स्थापयामः, विरमामः. अत्र प्रश्नाः सन्ति वा? धन्यवादः आचार्य. अत्र दृश्यन्ते अजितै. ओके, तत्र किञ्चिदिव तत्र शङ्कराचार्याणां भाष्ये प्रमथनातिशीलम् एवं भूतस्य मनसः निग्रहं, मनः वायोरिव निग्रहम्. अनन्तरश्लोके किमस्ति? अनन्तरश्लोके अपि शङ्कराचार्याणां भाष्ये तत्र विशेषः नास्ति. विषय अभ्यासेन, अभ्यासशब्दस्य शङ्कराचार्याः एवं लिखन्ति. अभ्यासो नाम चित्तभूमौ कस्यांचित्. चित्तभूमि इत्युक्ते अनेके चित्तभूमयः भवन्ति खलु. चित्तभूमयः इत्युक्ते मनसः स्थितिः इति. मनसः स्थितिः एव एकस्मिन् विषये यदा चिन्तनं भवति, चित्तस्य विक्षिप्तभूमिः, चित्तभूमयः, विक्षेपः किमपि वर्तते वैराग्य तत्र योगसु शास्त्रे दृष्ट्वा वदिष्यामि. चित्तभूमौ कस्यांचित् समानप्रत्यय आवृत्तिः इति लिखन्ति ते. वैराग्यं नाम दृष्ट अदृष्ट इष्टभोगेषु दोषदर्शन अभ्यासः. दृष्टादृष्ट इष्टविषयाः भवन्ति खलु, दृष्टविषयेषु अदृष्टविषयेषु. दृष्टविषयेषु इति इत्युक्ते अस्मिन् लोके इति.
अदृष्ट इत्युक्ते परस्मै परत्र परत्र इत्युक्ते आंशमिकलोकः इति वदामः खलु, स्वर्गलोकसुखानि इति वदामः खलु, तानि तत्र दृष्टादृष्ट इष्टभोगेषु दोषदर्शनाभ्यासात्, दोषाः मया उक्ताः इदानीमेव, अभ्यासात् वैतृष्ण्यं, वैतृष्ण्यम् इत्युक्ते विगतातृष्णा, विगतातृष्णा यस्यां स्थितौ तत् सा स्थितिः वैतृष्ण्यम् इति, वैतृष्ण्यम् इत्युक्ते डिसैर्लेस्नेस् इति वक्तुं शक्नुमः, वैतृष्ण्यं तेन च वैराग्येण गृह्यते, गृह्यते विक्षेपरूपः प्रचारः चित्तस्य, सर्वत्र चित्तं कथं भवति, सर्वत्र विक्षिप्तं भवति चित्रं, सर्वत्र विक्षिप्तम् इत्युक्ते इतस्ततः इतस्ततः एकस्मात् वस्तु वस्तुनः सकाशात् अन्यत्र गच्छति, अन्यत् तस्मात् अन्यत्र गच्छति, तस्मात् अन्यत्र गच्छति, एवं विक्षिप्तं भवति मनः अथवा चित्तम्, एवं तत् मनः गृह्यते, निगृह्यते अथवा निरुध्यते इत्यर्थः इति शङ्कराचार्याणां भाष्यमेवमस्ति अस्य श्लोकस्य. वयमिदानीं विरमामः. हरिः ओं तत्सत्.